श्रीदुर्गाष्टोत्तरशतमानावली। ॐ दुर्गये नमः। ॐ शिवाय नमः। ॐ महागौर्ये नमः। ॐ महालक्ष्मी नमः। ॐ चण्डिकायै नमः। ॐ सर्वज्ञे नमः। ॐ सर्वलोकेशाय नमः। ॐ सर्वकर्मफलप्रदाये नमः। ॐ सर्वतीर्थमये नमः। ॐ पुण्यये नमः। ॐ देवयोनाये नमः। ॐ अयोनिजाय नमः। ॐ भूमिजाय नमः। ॐ निर्गुणाय नमः। ॐ आधारशक्तिये नमः। ॐ अनीश्वराय नमः। ॐ निरङ्कारे नमः। ॐ निर्गुणाय नमः। ॐ सर्वगर्वमर्दिने नमः। ॐ सर्वलोकप्रियये नमः। ॐ वाणीये नमः। ॐ सर्वविद्याधिदेवताय नमः। ॐ पार्वती नमः। ॐ वनिषाय नमः। ॐ विन्ध्यवासिन्ये नमः। ॐ महामात्रे नमः। ॐ कोटिसूर्यसमप्रभाय नमः। ॐ तेजोवसते नमः। ॐ देवताय नमः। ॐ देवमात्रे नमः। ॐ वहिरूपाय नमः। ॐ सत्यतेजसे नमः। ॐ वर्णरूपये नमः। ॐ गुणश्राये नमः। ॐ गुणमध्ये नमः। ॐ गुणत्रय वर्जिताय नमः। ॐ कर्मज्ञानप्रदाये नमः। ॐ कान्तये नमः। ॐ सर्वसंहारकारिणे नमः। ॐ धर्मज्ञानाय नमः। ॐ धर्मनिष्ठये नमः। ॐ सर्वकर्मवर्जिताय नमः। ॐ कामक्षये नमः। ॐ कामसंहरित्रे नमः। ॐ शङ्ख्ये नमः। ॐ शाम्भवे नमः। ॐ शान्तये नमः। ॐ चन्द्रसूरग्निलोचनाय नमः। ॐ सुजये नमः। ॐ कामक्रोधविवर्जिताय नमः। ॐ जयभूमिष्ठाय नमः। ॐ जाह्नविने नमः। ॐ जनपूजिताय नमः। ॐ शास्त्रये नमः। ॐ नित्यये नमः। ॐ शुभये नमः। ॐ चन्द्रार्धमस्तकाय नमः। ॐ भरतये नमः। ॐ शास्त्रमये नमः। ॐ ब्रह्मये नमः। ॐ कल्पये नमः। ॐ कराळये नमः। ॐ कृष्णपिङ्गलाय नमः। ॐ ब्राह्म्ये नमः। ॐ नारायणे नमः। ॐ रौद्रे नमः। ॐ चन्द्रामृतपरिशुद्रताय नमः। ॐ ज्येष्ठये नमः। ॐ इन्द्राय नमः। ॐ महामाये नमः। ॐ जगद्दृष्टाधिकारिणे नमः। ॐ ब्रह्माण्डकोटिसंस्थतानायिने नमः। ॐ कामिने नमः। ॐ कमलालये नमः। ॐ कात्यायने नमः। ॐ कलातीताय नमः। ॐ योगनिष्ठाय नमः। ॐ योगित्याय नमः। ॐ कालसंहारकारिणे नमः। ॐ योगिगम्ये नमः। ॐ तपस्विने नमः। ॐ ज्ञानरूपाय नमः। ॐ निराकाराय नमः। ॐ भक्ताभीष्टफलप्रदायिने नमः। ॐ भूतात्मिकाय नमः। ॐ भूतये नमः। ॐ भूतधारिणे नमः। ॐ स्वादये नमः। ॐ नारीमध्यागताय नमः। ॐ भूतमात्रे नमः। ॐ षडधारातिवर्धिने नमः। ॐ मोहितांशुभवे नमः। ॐ शुभ्रये नमः। ॐ सूक्ष्मये नमः। ॐ मात्राये नमः। ॐ निरालसाय नमः। ॐ निर्मगाय नमः। ॐ नीलसङ्काशाय नमः। ॐ नित्यानन्दाय नमः। ॐ हरये नमः। ॐ पराय नमः। ॐ सर्वज्ञानप्रदायिने नमः। ॐ अनन्ताय नमः। ॐ सत्याय नमः। ॐ दुर्लभरूपाय नमः। ॐ सरस्वते नमः। ॐ सर्वाङ्गताय नमः। ॐ सर्वाभीष्टप्रदायिने नमः। ॐ इति श्री दुर्गाष्टोत्तरशतमानावली सम्पूर्णम्।